विश्वादक्षक्षोरोता विश्वतो मुखो विश्वतो बाहुरोता विश्वात सपात शम्बाहुव्यन्दमति सम्पदत्रिध्यावा भूमि जनयन् देव एकः ॐ गङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय च धीमहि तन्नो दन्तिः प्रचोदयात् ॐ गणम्बिकायै च विद्महे कर्मसिद्ध्यै च धीमहि तन्नो गौरिः प्रचोदयात् ॐ अञ्जनीसुताय विद्महे वायुपुत्राय च धीमहि तन्नो हनुमत् प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय च धीमहि तन्नो रुद्रः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय च धीमहि तन्नो विष्णुः प्रचोदयात् ॐ दासरथाय विद्महे सीतावराय च